नमस्ते भार्गवश्रेष्ठ देवदानव पूजित वृष्टिरोध प्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानि पितास्तुभ्यं वेद वेदांगपारगः परेण तपसा शुद्ध शंकरो लोकशंकरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डल मध्यस्थ स्वभासा भासिताम्बरः यस्योदयेन जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याति हरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दनः। ययाति गुरवे तुभ्यं नमस्ते कविनन्दनः। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितफलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेद् राज्यं स्त्रीकामः स्त्रियमुत्तमाम्। भृगुवारे प्रयत्नेन पठितव्यं सामहितैः। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। इति श्री शुक्रस्तोत्रम्।